अभिवादे अहमस्मि नारायण दत्तमिश्रः अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे आदौ प्रमुखाः वार्ताः। संसदः अर्थसंकल्पना सत्रात् पूर्वं केन्द्रप्रशासनेन अद्य आकारितं सर्वदलीयम् उपवेशनं श्वः प्रभृति समारभेत अर्थसंकल्पना सत्रं। फरवरी मासस्य प्रथमे दिनाङ्के अर्थसंकल्पनापत्रकं सदने उपस्थापिष्यते। दिल्ली निर्वाचन प्रचारः चरमं स्पृशति। अमित शाह जेपी नड्डा इत्येतयोः जनसभाः अद्य। अपरत्र केजरीवालेन सह अखिलेश यादवः कुर्यात् आप दलार्थं प्रचारम्। पंजाब प्रशासनम् इति उट्टङ्किते याने अतिमात्रं रोक्कधनम् अवाप्तं दिल्ल्याम्। अथ मद्यसामग्री अपि ततः अवाप्ता। आप इत्येतस्य दलस्य प्रचारफलकानि अपि याने प्राप्तानि। भाजपा अथ कांग्रेस इत्येताभ्यां दलाभ्यां प्रकरणे एतस्मिन् आपदलम् आक्षिप्तम्। गाजा संघर्ष विराम सहमतेः अनुसारं हमास समूहः अद्य इस्राएल सम्बद्धान् 3 अथ थाईलैंड सम्बद्धान् 5 बन्धकान् मोचयेत्। 10,000 पैलेस्टाइन बन्धकाः अपि भवेयुः मुक्ताः। अवैध प्रवासिनः विश्वस्य सर्वथा दुष्कर कारावासे ग्वांतनामो बे इत्यत्र विस्थापयिष्यन्ते इति अस्ति डोनाल्ड ट्रम्प इत्यस्य घोषणा। क्यूबा देशेन तावत् योजनायाः कृता भर्त्सना। साम्प्रतं वार्ताः विस्तृतीकृताः। संसदः अर्थसंकल्पना सत्रं श्वः प्रभृति अर्थात् तत्र जनवरी मासस्य 31 दिनाङ्के समारभेत। ततः पूर्वम् अद्य प्रशासनेन सर्वदलीयम् उपवेशनम् आकारितमस्ति। उपवेशने संसदीय कार्यमन्त्री विपक्षिनेतृभिः सह संसदः कार्याचरणं सुचारुतया सञ्चालयितुं सहमतिं कारयेत्। प्रशासनस्य प्रयासः स्यात् यत् विपक्षः येषु विषयेषु सदने चर्चां वाञ्छति तेषु विषयेषु चर्चा जायेत। अवधेयास्पदम् अस्ति यत् फेब्रुवरी मासस्य प्रथमे दिनाङ्के अर्थसंकल्पनापत्रकं सदने उपस्थापितं भवेत्। प्रधानमन्त्री पूर्वोत्तरवर्तिन्याः दिल्ल्याः गोण्डा क्षेत्रात् विधानसभा निर्वाचनानुगुणं जनसभां समारब्धवान्। विकसित दिल्ली संकल्प सभायां प्रधानमन्त्री अरविन्द केजरीवालस्य तद्वक्तव्यस्य विषये दुःखं प्रकटितवान्, यस्मिन् सः हरियाणा राज्यम् अधिक्षिप्तवान् यत् यमुना नद्यां विषवर्धनं करोति हरियाणा राज्यमिति। प्रधानमन्त्रिणा उक्तं यत् धर्मपरायणमस्ति हरियाणा राज्यं, यत्रत्याः नागरिकाः किं वा युवानः सततं देशस्य सेवाविषये तद्रक्षणविषये च चिन्तयन्ति। अतः हरियाणा राज्यं तत्रत्य नागरिकान् च उद्दिश्य एवं अनर्गलप्रलापः अरविन्द केजरीवालस्य केवलं तत्पक्षतः साध्यमानं राजनीतेः कुरूपत्वमात्रमेव दर्शयति इति धिक्। प्रधानमन्त्री अवदत् यत् साम्प्रतम् आपदलसम्बद्धं लुण्ठनम् असत्यं च न सोढुं शक्यते इति। फेब्रुवरी मासस्य 5मे दिनाङ्के जनता अवश्यमेव सुनिर्णयं विधास्यति। तेन सहैव आश्वासनं दत्तं तेन यत् किमपि प्रशासनं नाम भवतु जनकल्याणयोजनाः कदापि न अवरुद्धा भवेयुः इति। अत एव 14,200 वर्षे अपि तदीयप्रशासनेन मनरेगा इत्येषा योजना न निरुद्धा। प्रत्युत तद्गतभ्रष्टाचारोन्मूलनं विधाय तत्र पारदर्शित्वं समानीतम्। आपदलीयाः तावत् असत्याक्षेपं परिहरन्तु इति प्रधानमन्त्रिणा दृढतरं तत्र उक्तम्। साथियों, इनकी झूठ बोलने की ताकत इतनी है कि आपको जरा मेहनत ज्यादा करनी होगी, क्योंकि चेहरा इतना भोला भाला करके झूठ बोलते हैं। आपने वो चार्ल्स शोभराज का नाम सुना होगा। वो जाना माना ठगी था, लेकिन ठगी करने में ऐसा एक्सपर्ट था कि हर बार लोग गलती कर बैठते थे, हर बार लोग फंस जाते थे। और इसलिए ऐसे लोगों से संभल के रहना बहुत जरूरी होता है। प्रधानमन्त्री नरेन्द्र मोदी मेक इन ओडिशा इत्यस्य द्विदिवसीये सम्मेलने तत्र किं वा सम्मेलनगतायां प्रदर्शन्यां खनन नवीकरणीयोर्जा सम्बद्धान् प्रविधीन् निभालितवान्। प्रधानमन्त्री प्रतिपादितवान् यत् प्राक्कालतः एव दक्षिणपूर्वदिग्वर्तिने एशिया महाद्वीपखण्डाय
ओडिशाक्षेत्रं मुख्यद्वारभूतमासीदिति। तेन इतः पश्चात् तत्र ओडिशाराज्ये निवेशसम्भावनाविषये अपि विशिष्य उक्तम्। पूर्वी भारत को देश के विकास का ग्रोथ इंजन मानता हूं और ओडिशा की इसमें एक बड़ी भूमिका है। आज इस क्षेत्र में संभावनाओं के इतने द्वार खुल रहे हैं जितने आजादी के बाद पहले कभी नहीं खुले। यही समय है, सही समय है। ओडिशा की इस विकास यात्रा में आपका निवेश आपको सफलता की नई बुलंदियों पर पहुंचाएगा और ये मोदी की गारंटी है। ह्यः अर्थात् बुधवासरे जाते केन्द्रीय मंत्रिमंडलीय उपवेशने मंत्रिमंडलेन बृहत् निर्णयाः स्वीकृताः। सूचना प्रसारणमन्त्री अश्विनी वैष्णवः एतेषां निर्णयानां विषये संसूचितवान्। विहितेषु निर्णयेषु एकः निर्णयः एथेनॉल इत्येतेन सम्बद्धः अस्ति। आर्थिकप्रकरणानां मन्त्रिमण्डलीया समितिः एथेनॉल इत्यस्य मूल्यस्य अभिवर्धनम् अङ्ग्यकरोत्। सहैव मन्त्रिमण्डलेन राष्ट्रियविशेषखनिजाभियानमपि अनुमतम्। देशस्य अर्थव्यवस्थायै क्रिटिकल मिनरल इत्येषाम् अर्थात् विशिष्टखनिजानां माहात्म्यम् अवलोक्य एतस्मै अभियानाय मन्त्रिमण्डलेन 316 कोटिरूप्यकात्मकः अनुदानराशिः स्वीकृतः। एतस्य उद्देश्यमस्ति खनिजक्षेत्रे देशः सर्वथा आत्मनिर्भरः स्यात्, तद्दिशि च अग्रेसरः भवेत् इति। दिल्ल्याः विजयचतुष्पथे बीटिंग द रिट्रीट इत्येतेन समायोजनेन सह ह्यः गणतन्त्रदिवससमारोहस्य साकल्येन समापनम् अभवत्। समारोहे भारतीयसैन्यबलानां वाद्यवृन्दैः विशिष्टरचनाः श्राविताः। एतस्मिन् अवसरे राष्ट्रपतिपदासीना द्रौपदी मुर्मुः, प्रधानमन्त्री नरेन्द्र मोदी अथ अन्ये अपि गणमान्याः उपस्थिताः आसन्। भारतीयान्तरिक्षानुसन्धानसङ्घटनं पुनरपि कीर्तिमानं विशिष्टम् अर्जितवत्। श्रीहरिकोटास्थलात् GSLV-F-15 इत्येतस्य सफलं प्रक्षेपणं ह्यः सञ्जातं। ध्यातव्यमस्ति यत् अन्तरिक्षे भारतीयान्तरिक्षानुसन्धानसङ्घटनस्य शतसङ्ख्याकः पदक्षेपविशेषः ह्यः एवं सम्पन्नः। GSLV-F-15 इत्याख्यप्रक्षेपणमाध्यमेन वस्तुतः दिशादर्शकोपग्रहप्रक्षेपणपरः शततमाभियानसम्बद्धः इतिहासः सृष्टं गतः इति विशेषः। भारतीयान्तरिक्षानुसन्धानसङ्घटनस्य अभिनवः अध्यक्षः V. नारायणन् इत्यसौ एतदुपलब्धिविषये स्वविचारान् प्रकटितवान्। ध्यातव्यमस्ति यत् पदक्षेपः एषः तदीयकार्यकालस्य आरम्भे एव सम्पन्नः। विदेशमन्त्री डॉक्टर एस जयशंकरः संयुक्त अरब अमीरातदेशस्य आधिकारिक यात्रां सम्पादितवान्। स्वयात्रावधौ विदेशमन्त्री संयुक्त अरब अमीरातदेशस्य अधिकारिणः सम्मिल्य द्वयोः देशयोः मध्ये घनिष्ठसम्बन्धसमीक्षणं विहितवान्। विदेशमन्त्रिणः जयशंकरस्य एतया यात्रया देशद्वयगतानां व्यापकनीतिसम्बन्धानाम् इतोपि वर्धनाय अवसरः प्राप्येरन्। विदेशमन्त्री संयुक्त अरब अमीरातदेशस्य उपप्रधानमन्त्रिणं किं वा विदेशमन्त्रिणं शेख अब्दुल्ला बिन जायेद अल नाह्यान् इत्येतं विशेषतः अमिलत्। विदेशमन्त्री एतस्मिन् विषये समसूचयत् यत् द्वयोः देशयोः मध्ये व्यापकनीतिगतसम्बन्धानां वर्धनार्थं विस्तरेण चर्चा अभवत् इति। द्वौ नेतारौ क्षेत्रीयवैश्विकस्थित्यनुगुणमपि स्वमन्तव्यादिकं प्रस्तुतवन्तौ। ध्यातव्यमस्ति यत् संयुक्त अरब अमीरातदेशः भारतार्थं तृतीयः सर्वतः बृहत् सहयोगी अथ निर्यातकः च अस्ति। अथ महाकुम्भसम्बद्धा वार्ता।
महाकुंभे ह्यः मौन्यमावस्यावसरे कोटिश्रद्धालुजनानां पुण्यावगाहनार्थं विशेषसमुपस्थितिः दृष्टिं गता। श्रद्धालुभिः ह्यः द्वितीयामृतस्नानकाले विशेषपुण्यावगाहनं विहितम्। यद्यपि ततः पूर्वं संगमतटे अधिकसम्मर्दकारणात् जनसम्भ्रमे सति साधुसत्पुरुषस्थलविशेषे जायमानम् अमृतस्नानं बहुकालं यावत् निरस्तप्रायम् अभवत्। अधिकसम्मर्दसम्भ्रमे वस्तुतः अनेके जनाः हताः आहताः अपि। एतं घटनाक्रमम् उद्दिश्य महाकुम्भमेला प्रशासनेन दुःखं प्रकटय्य सर्वे श्रद्धालवः संगमतटम् अतिरिच्य अपि गंगा यमुना नद्योः तटयोः अपि स्नानार्थं विशेषतः परामृष्टम्। साम्प्रतम् अन्ताराष्ट्रियाः वार्ताः। गाजा संघर्षविरामसहमतेः अनुसारं हमास समूहः अद्य इस्रायेल सम्बद्धान् 3 अथ थाईलैंड सम्बद्धान् 5 बन्धकान् मोचयेत्। 10,000 पैलेस्टाइन बन्धकाः अपि मुक्ताः भवेयुः इत्यस्ति विशेषज्ञातव्यबिन्दुः। कैलाशमानसरोवर यात्रायाः समारम्भणाय भारत-चीन-देशयोः मिथः सहमतिः जाता अस्ति। वस्तुतः सहमतिपरः निर्णयः एषः भारतस्य विदेशसचिवस्य विक्रम मिस्री इत्यस्य चीनदेशयात्राक्रमे जातः। विनिर्णयानुसारेण तावत् मानसरोवरयात्रा एषा एतस्मादेव वर्षात् समारब्धा स्यात्। देशद्वयमध्ये एतस्मिन्नेव क्रमे साक्षात् विमानसेवाविषये अपि सैद्धान्तिकी सहमतिः जाता अस्ति। स्वीये चीनदेशयात्राक्रमे विदेशसचिवं विक्रम मिस्री इत्येतं चीनदेशस्य विदेशमन्त्रिणं वांग यी इत्येतं समेत्य चीनदेशस्य अन्ये वरिष्ठनेतृभिः तत्र सम्मिल्य कैलाशमानसरोवरयात्रायाः समारम्भणविषये विनिर्णीतमस्ति इति अवधेयास्पदम्। गाजा क्षेत्रतः पैलेस्टाइन देशवास्तव्यानां स्वीये देशे आवसति व्यवस्था समुपपादनाय संयुक्तराज्यामेरिकीयेन राष्ट्रपतिना डोनाल्ड ट्रम्प इत्येतेन प्रदत्तः परामर्शः जॉर्डन इजिप्ट इत्येताभ्यां देशाभ्यां सर्वथा निराकृतः। वस्तुतः संयुक्तराज्यामेरिकीयः राष्ट्रपतिः डोनाल्ड ट्रम्प इत्यसौ परामृष्टवान् आसीत् यत् पैलेस्टाइन देशवास्तव्यानां गाजा क्षेत्रतः विस्थापने सति तेषां वैधावसतिव्यवस्था जॉर्डन इजिप्ट इत्येताभ्यां देशाभ्यां करणीया इति। यद्यपि पैलेस्टाइन देशस्य राष्ट्रपतिः एतं परामर्शं भृशं भर्त्सितवान्। अपरत्र इस्रायेल पक्षतः ट्रम्प इत्येतस्य विचारः उत्कृष्टः निरूपितः। संयुक्तराज्यामेरिकादेशस्य राष्ट्रपतेः ट्रम्प इत्येतस्य पदसम्भालनात् परमेव अनेके घटनाक्रमाः मुख्याः जायमानाः सन्ति। एतस्मिन्नेव क्रमे अचिरात् कोलम्बिया देशस्य निर्वाचनपरस्य विमानद्वयस्य स्वीयक्षेत्रे अवतारणनिषेधात्मकात् उद्घोषणात् परं प्रतिशतं 25-मितः करः अपि प्रवर्तितः आसीत्। ततः कोलम्बिया देशेन अपि तावत् प्रत्युत्तरे संयुक्तराज्यामेरिकीयवस्तूनि उद्दिश्य प्रतिशतं 50-मितः करः प्रवर्तितः आसीत्। परं वर्धमानापीडकारणात् किं वा संयुक्तराज्यामेरिकीयप्रभुत्ववशात् कोलम्बिया देशेन स्वपक्षतः प्रत्युत्तरे उद्घुष्टः करप्रवर्तनादेशः स्वकीयः प्रत्यावर्तितः। वस्तुतः सकलः अपि घटनाक्रमः एषः संयुक्तराज्यामेरिकादेशस्य सुरक्षां निध्याय तत्रत्य राष्ट्रपतिपक्षतः आरब्धानां पदक्षेपाणां प्रतिनिधिमात्रम् इति प्रोच्यमानमस्ति। एतद्धि वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।